श्रीलक्ष्मी कवचस्तोत्रम् लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री दणधात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी मगोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोगिनी जयंकरी मगारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूट निवासिनी भयं अरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्मगा पुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यं एकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचस्यास्य पठनं धनपुत्रविवर्धनम् भीतिविनाशनो चैव त्रिषु लोकेषु कीर्तितो भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणागलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनो मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत्यति कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवत् भवेत् मृत्युं व्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेत्वा पाठयेत्वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तस्तो लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गगने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनात् धारणादस्य जयमाप्नोति निश्चितो अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यधि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनो शृणुयाद्यः शुद्धबुद्ध्या दौमासौ विप्रवक्त्रतः सर्वान् कामानवाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगात् विमुच्येत पठनात् मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेगेनाग्निचौरभयं क्वचित् शृणुयात् धारयेत्वापि पठित्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः भगुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्ति सदा लक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः।
ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः।
ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि धनं देहि आयुर्देहि यशो देहि सौख्यं देहि। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ரொம்ப அற்புதமான மந்திரம், கைமேல் பலன் தரக்கூடிய லக்ஷ்மி ஹோமத்தில் கூறக்கூடிய மந்திரத்தை உங்களுக்காக 18 முறை உச்சாடனம் செய்து இந்த பதிவில் தரப்பட்டிருக்கு. தெரியாத பேருக்கு பகிருங்கள், அவர்களும் பயனட்டும் கூறி நாளைக்கு இன்னொரு சந்திக்கலாம். ஜெய் ஜெய் சங்கர, ஹரஹர சங்கர, மகாபிரிவா போற்றி.